अङ्गं हरे पुलकभूषणमाश्रयन्ती मृगाङ्गदेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिर्पङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्र प्राणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाय विश्वामरेन्द्रपदविभ्रं दानदक्षा आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्थ मिन्दीवरोदरसहोदरमिन्दिराय आमीलिताक्षमधिगम्य मुदा मुकन्द मानन्दकन्दमनिमेष मनमङ्गतन्त्रम् आकेकरस्थितकनीकि पक्षमनेत्रम् भूत्यै भवेन्मं भुजङ्गशयनाङ्गनाया बाहन्तरे मधुजितः श्रितकौत्स्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलानलाया कालाम्बुदानि ललितो रसिकैटभारे धारार्धरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्ति भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजिमधु मथिनी मन्मथेन मया पतेद्यः मन्थरमीक्षणार्धम् मन्दालसञ्चमकरालयकन्दकाया दद्याददयानुपवनो द्रविणाम्बुधारा अस्मिन् किञ्च विहङ्ग शिशो विषण्णे दुष्कर्मधर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाहा इष्टाविशिष्टमतयोऽपि यया दयाद्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते दृष्टिः प्रहष्टकमलो दरदीप्तरेष्टाम् पुष्टिं कृषिष्ट मम पुष्करविष्टराय गीर्देवतेति गरुड ध्वजसुन्दरीति शाकम्भरीति शशि शेखरवल्लभेति सृष्टिस्थितप्रलय केलिषु संस्थिताय तस्यै नमस्त्रिभुवनैक गुरोस्तरुण्ये श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवाय शक्त्यै नमोऽस्तु शतपत्रनिकेतनाय पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभाय नमोऽस्तु नालिकनिभाननाय नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभाय सम्पत्कराणि सकले इन्द्रिनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षी त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदाः सन्तनोति वचनाङ्गमानसे सत्त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिल्ये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्ववाहिनी विमलचारु जलबलुताङ्गीं
प्रातर्नमामि जगतां जननीमशेष लोकादिनाथ गृहिणी ममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरिताङ्गितैरपाङ्गे अवलोकय मां किञ्चिनानां प्रथमं पात्रं कृतं दयाया स्तुवन्ति ये स्तुतिभिर्भूमिवन्द्यं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गे अवलोकय मां किञ्चिनानां प्रथमं पात्रं कृत्रिमं दयायः स्तुवन्ति ये स्तुतिभिर्भूमिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमा गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयः इति श्रीमच्छङ्कराचार्यविरचितं कनकधारास्तोत्रम्